गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। मदिरिह गुणसक्ता पन्दकृत्येष्वसक्ता त्वमृतकृत परुन्दे भक्तियोगस्तु सक्तिं महदणुकमलभ्या भक्तिरेवात्र साध्या कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। प्रकृति महतहंकारा च मात्रा च भूतान् अभिहृतपिता साक्षी पुरुष पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्याः कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। प्रकृतिगतगुणौकैः नाज्यते पुरुषोऽयं यदिदु चजति तस्यां तद्गुणास्तं भजेरन् मदनु भजन तत्पलोचनैः साप्यभेयात् कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। विमलमधिरुपातैः आसनात्यैर्मदङ्कं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेदानुवेलं कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। मम गुणगणलीला कर्णनै कीर्तनात्यैः मयि सुरसरिदोग प्रज्ञचिन्तानुवृत्तिः भवति परमभक्तिः सागि मृत्योर्विजेत्री कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। अहग बहुलहिंसा चञ्जिदार्तैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यादनां मय्यभक्तः कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। युवति जठरकिन्नो जातबोधोऽप्यकाण्ठे प्रसवकलितबोधः पीठयोल्लङ्घ्य बाल्यं पुनरपि पदमुख्य देवदारुण्यकाले कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपकामी मयि निहितमकामं कर्म तु तत्पदार्थं कपिलधनुरिति त्वं देवहूत्यैन्यकातिः। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुतृक्य त्वं कदो योगिसङ्कैः विमलमधिरदासौ भक्तियोगेन मुक्ता त्वमभिजनहितार्थं वर्तसे प्रागुदीच्याम्। परम किमु बहुत्या त्वत्पदाम्बोजभक्तिं सकलभयविनेन्द्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तत्पितूयामयान्मे गुरुपवनपुरेश्वर त्वय्युपादस्व भक्तिम्। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।